अस्तु। सर्वेभ्यः नमस्कारः। अद्य नमस्कारः। अग्रिम चर्चाकार्यक्रमम् आरम्भं कुर्मः। सर्वेभ्यः नमस्कारं कृत्वा आह्वानं करोमि। इदानीं वयं पञ्चतन्त्रकथा अद्य पठनकार्यक्रमं कुर्मः। प्रथमं वन्दे मातरं गीतं गीत्वा अग्रे गच्छामः। शारदा भगिनी। अस्तु महोदय, नमस्कारः। सर्वेभ्यः मम नमस्कारः। वन्दे मातरं, वन्दे मातरं, सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरम्। शुभ्रजोत्स्ना पुलकितयामिनीं पुल्लकुसुमित द्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम्। वन्दे मातरम्। धन्यवादः। इदानीं प्रार्थना आरम्भं कुर्मः। शुक्लाम्बरधरं आम्। विष्णु। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रवतु। ॐ श्रीमहासरस्वत्यै नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पद्मपत्रविशालाक्षी पद्मकेसरवर्णिनी नित्यं पद्मालया देवी सा मां पातु सरस्वती। ॐ सरस्वती। सरस्वती ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नमस्कारः। अस्तु। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नमस्कारः। नमस्कारः। इदानीं अस्माकं गुरुवर्यः न आगतवान् स्यात्। चिन्ता मास्तु, अहम् आरम्भं कुर्मः। अस्तु महोदय। वयम् आरम्भं कुर्मः। प्रथमं कः? भगिनी, भवती आरम्भं करोतु, पठनम् आरम्भं करोतु मूलम्। आं महोदय। अथ पश्यति पश्यति तं खलु? आं महोदय। अथ तं तदवस्थमालोक्य वर्तमानः परं तदवस्थम् विषादम् आलोक्य तदवस्थम् आलोक्य तदवस्थमालोक्य वर्धमानः परं विषादम् अगमत्। तदर्थं च स्नेहात् अ, स्नेहात् हृदय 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 स्थिरात्रं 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 त्रिरात्रं प्रयाण भंगम अक्रोत् भंगम अक्रोत्। अथ तं विषण्णमालोक्य सार्थिकैरभिहितं भोः श्रेष्ठिन् किमेवं वृषभस्य कृते सिंहव्याघ्र अहं न पश्यामि महोदय। आरो कर्सर् भवतु अद सिंह समाकुले समाकुले स्मिन्वने समस्तार्थ स्वाम भावा अपि अयस् अस्मिन् वने अस्मिन् वने अस्मिन् वने बहव
बहवाप्येऽस्मिन् स्मिन् वने अस्मिन् वने, यू शुड से अस्मिन् अस्मिन् वने। अस्मिन् वने हाँ, समस्तसार्थस्तत्त्वा सन्देहे नियोजितः। तो इति श्लोकमस्ति, वाक्यमस्ति। तदनन्तरं पदच्छेदः। पदच्छेदः कः कः पठति? अग्रः मुरलीकृष्णमहोदय आम् सर्। पदच्छेदः अथ पठतु वा? अथ तं हाँ, तदवस्थम् हम्म, आलोक्य हम्म, वर्धमानः परं हम्म, विषादम् हम्म, अभवत्। हम्म, हम्म, तदर्थं च हम्म, स्नेहार्द्रहृदयः हाँ, त्रिरात्रं प्रयाणभङ्गम् अकरोत्। हम्म, अध तं विषण्णम् आलोक्य साधिकैः अभिहितं, भोः श्रेष्ठिन्, किम् एवं वृषभस्य कृते सिंहव्याघ्रसमाकुले बह्वपाये अस्मिन् वने समस्तसार्धः त्वया सन्देहे नियोजितः। हम्म। अत्र शारदा भगिनी एकं दोषम् अत्र अहं दृष्टवान्। भङ्गम् अकरोत् नास्ति, भङ्गम् अकरोत् भङ्गं भङ्गम् अकरोत्, अत्र किञ्चित् DTP दोषं कृतवान् अहम्। अस्तु, अत्र वाक्ये, मूलवाक्ये प्रयाणभङ्गम् अकरोत्, करोत्। प्रयाणभङ्गम् अकरोत्, ककारं रकारं मिलित्वा DTP कृतवान् अहम्। अस्तु, तत् समीकरणं कृत्वा पुनः प्रेषयामि। तदनन्तरं अत्र पदच्छेदः अभवत्। इदानीं वयं तत्र पद्मजादि पद्मजा, महोदय महोदय। हा, पदच्छेदः अभवत्। तात्पर्यं पठतु। अस्तु महोदय। हम्म, दुरवस्थाम् हम्म, आपन्नं वृषभं दृष्ट्वा हम्म, वर्धमानकः अत्यन्तं दुःखं प्राप्नोत्। हम्म, तत्स्नेहेन आर्द्रहृदयः सः तं तत्र परित्यज्य गन्तुम् अनिच्छन् प्रयाणभङ्गं कृत्वा तिस्रः रात्रीः तत्रैव यापितवान्। तथापि सञ्जीवकस्य स्थितिः उत्तमा न जाता। अनेन वर्धमानकः अतीव विषण्णः जातः। तं दृष्ट्वा सहायात्रिणः अवदन्, भोः श्रेष्ठिन् वा महोदय? एकनिमिषं किञ्चित् ओङ्कारं स्थापयामि। श्रेष्ठिन्। ओङ्कारं शृणोति वा? हा, पुनः एकवारं पठतु तात्पर्यं। अ, प- दुरवस्थान्तः वा महोदय? दुरवस्थान्तः। हम्म, दुरवस्थाम् आपन्नं वृषभं दृष्ट्वा हम्म, वर्धमानकः अत्यन्तं दुःखं प्राप्नोत्। हम्म। तत्स्नेहेन आर्द्रहृदयः तत्र परित्यज्य गन्तुम् अनिच्छन् प्रयाणभङ्गम्। पुनः तन् तन् स्नेहेन आर्द्रहृदयः ओ, सः। क्षम्यतां महोदय, क्षम्यताम्। अत्र अहं जूम् कृतवती। तत्स्नेहेन आर्द्रहृदयः सः तं तत्र परित्यज्य गन्तुम् अनिच्छन् प्रयाणभङ्गं कृत्वा तिस्रः रात्रीः तत्रैव यापितवान्। तथापि सञ्जीवकस्य स्थितिः उत्तमा न जाता। अनेन वर्धमानकः अतीव विषण्णः जातः। तं दृष्ट्वा सह सहायात्रिणः वा सहयात्रिणः वा महोदय? एकनिमिषम्। सहायेन पिङ्गलकः सस्य वृषभस्य गम्भीर स्वरं दूरदेव अच्छृणोत्। तस्य हृदये व्याकुलता उत्पन्ना।
सः भयेन स्वस्य गोपालिका अत्र नास्ति, कुत्र अस्ति? निमिषम्। सहयात्रिणः ఉండాలి. आम् आं, भवती पश्यति वा कुत्र अस्ति? अद्य अस्माकं तात्पर्यस्य अन्तिमवाक्ये आखर्वाक्यं महोदय, प्रथमशब्दः. ओके, एकं निमिषं। जातः अतीव तं दृष्ट्वा सहायात्रिणः अवदन् खलु, तथापि सञ्जीवकस्य स्थितिः उत्तमा न जाता। अनेन वर्धमानकः अतीव विषण्णः जातः। तथापि सञ्जीवकस्य स्थितिः उत्तमा न जाता। अनेन वर्धमानकः अतीव विषण्णः जातः। तं दृष्ट्वा सहायात्रेण तं दृष्ट्वा सहायात्रिणः नास्ति अत्र, सहयात्रिणः महोदय, सहायात्रिणः एव, दीर्घं नास्ति, सहायात्रिणः। अस्तु पठतु। भोः श्रेष्ठिन् वा महोदय? एतदपि श्रेष्ठन् श्रेष्ठन्, इति अस्ति। श्रेष्ठन्, भो श्रेष्ठिन् इति अपि दोषमस्ति, श्रेष्ठिन् अस्ति, भो श्रेष्ठिन्, भो श्रेष्ठिन् अयमस्ति वनप्रदेशः। अयम् वनप्रदेशः। अत्रापि दोषः अस्ति महोदय। सिंहव्याघ्रादयः सिंहव्याघ्रादयः मिलित्वा कर्तुम् आवश्यकम्। अत्र सिंहव्याघ्रादयः हिंसप्राणिनः वा महोदय? हिंसप्राणिनः सन्ति। ओके, हिंसप्राणिनः सन्ति। हिंसा अस्ति महोदय, तत्र हिंसा नास्ति। अत्रापि दोषमस्ति। हा, हिंसप्राणिनः सन्ति। अन्यविधाः अपायाः अपि सन्ति। एतस्य वृषभस्य कृते सम्पूर्णमपि वणिक्-समूहं कृतः प्राणसङ्कटे पातितवान्। कुतः प्राणसङ्कटे पातितवान् इति। अस्तु, पुनः एकवारम् अवगाहनं कुर्मः। पुनः पठित्वा एकमेकं। सर पतितवान् और पातितवान् सर? पातितवान् एव खलु महोदय? पतितवान् पडवेशारु पातितवान्। सर्वेभ्यः किमर्थम् एतत् विषये विलम्बं कृत्वा अस्माकं कृते अपायम् आगच्छति खलु, तत् कारणात् पातितवान्। पतति पातितवान्। अस्तु, पातितवान् अर्थात् अवगतमस्ति खलु? निजन्तं। पुनः तात्पर्यम् आरम्भं कृत्वा स्वीयवाक्येन वदतु, प्रयत्नं करोतु। दुरवस्थाम् आपन्नां वृषभं दृष्ट्वा, क्षम्यतां महोदय, दृष्ट्वा नास्ति, अत्रापि दृष्ट्वा अस्ति। दृष्ट्वा वृषभं दृष्ट्वा वर्धमानकः अत्यन्तं दुःखं प्राप्नोत्। स्वीयवाक्येन वदतु। वर्धमानकः तं वृषभं दृष्ट्वा तस्य हेल्त्, आरोग्यः सम्यक् न। कथा किञ्चित् वदतु महोदय, पूर्वकथा किञ्चित् वदतु। संस्कृतेन वक्तुं किञ्चित् क्लेशः। पूर्वं किम् अभवत्? वर्धमानकः वर्तकः अस्ति। सः चिन्तयति, एकः वर्तकः आसीत्। सः चिन्तयति सुगन्धद्रव्याणि आनीय
विक्रयणं कर्तुं सर् एव एव कर्तुमेव सम्यक् भवति इति चिन्तयति अतः सः दूरदेशं गन्तुं सन्नद्धः आरब्धवान् अभवत् आरब्धवान् हा प्रस्थितवान् प्रस्थितवान् आरब्धवान् गन्तुं कृतवान् प्रस्थितवान् मार्गमध्ये तस्य एकः वृषभः यमुना नदीतीरे नदीतीरे पतितवान् पतितवान् पङ्के पतितवान् पङ्के पतितवान् अतः सः वृषभः गन्तुं न अशक्नु अग्रे गन्तुं अग्रे न शक्तो अग्रे गन्तुम् अशक्तः अग्रे गन्तुम् अशक्तः तं दृष्ट्वा वर्धमानकः अत्यन्तं दुःखितः महोदय हा तस्य तं दुरवस्था दुरवस्थाम् अत्र आरम्भः अभवत् अद्य आरम्भं तत्र आरम्भः भवति हा अस्तु महोदय तस्य दुरवस्था वर्धमानः दृष्टवान् तदेव दृष्टवान् दृष्ट्वा अतीव दुःखम् अनुभूतवान् अस्तु उत्तमं तदनन्तरं तत्स्नेहेन हृदयं द्रवित सञ्जीवकः तस्य गृहे जन्मं नीत्वा वर्धमानः अभवत् खलु सञ्जीवकः वृषभः वर्धमानस्य गृहे एव जन्मं नीत्वा तत्र एव वर्धमानः अभवत् वर्धितः अभवत् तस्य कारणात् पुत्रः सामान्ये सः चिन्तयति तथैव वर्धमानः अस्माकं गृहस्य सम्बन्धिनः तदेव चिन्तयति तत्कारणात् सः अत्यन्त आर्द्रहृदयः अभवत् तत्स्नेहेन हृदयः तत्स्नेहेन आर्द्रहृदयः अर्थात् किं वर्धमानः तत्स्नेहेन तत्सम्बन्धितस्नेहेन समानसम्बन्धितस्नेहेन आर्द्रहृदयः अभवत् आर्द्रहृदयः अर्थात् अत्यन्त दुःखः अभवत् दुःखानुभूतवान् इति हृदयः पीडितः अभवत् तस्य हृदये पीडितः अभवत् तदनन्तरं अतः तं परित्यज्य अग्रे गन्तुम् अनिच्छन् आसीत् सञ्जीवकं तं वृषभं परित्यज्य अग्रे गन्तुम् अनिच्छन् आसीत् तत्कारणात् प्रयाणभङ्गं कृतवान् तिस्रः रात्रिः प्रयाणभङ्गं कृतवान् तथापि सञ्जीवकः तत्र एव त्रिरात्रौ यापितवान् अर्थात् किं महोदय रात्रौ इति प्रयोगं कर्तुं शक्नुमः वा त्रयोः नास्ति तिस्रः रात्रिः तिस्रः रात्रिः तत्र एव स्थितवान् मतीतमानं वा महोदय रात्रि रात्रयः भवति वा इति मम द्वितीयविभक्ति खलु तिस्रः तु बहुवचन खलु तदपि द्वितीयविभक्ति एव ओ क्षम्यताम् अस्तु अस्तु महोदय तिस्रः रात्रिः अस्तु महोदय बहुवचनं स्त्रीलिङ्ग धन्यवादः तत्रैव स्थितवान् व्यापितवान् निवसितवान् स्पेण्ट् वदतु तथापि सञ्जीवकः पुनः स्वस्य स्वास्थ्यं न प्राप्तवान् स्वास्थ्यं न प्राप्तवान् सञ्जीवकः तस्य स्वास्थ्यं न प्राप्तवान्
अतः सर्वे एतद् दृष्ट्वा तत् वर्तमानकम् अबोधयन्। अबोधयन्। क्षम्यतां महोदय, बोधयन्। बोधयन् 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 अबोधयन् अबोधयन् एव सम्यक् अस्ति खलु। हा, अबोधयन् एव महोदय, क्षम्यतां। बोधयन् सम्यक्। लङ्लकारः अस्ति, लङ्लकारः अस्ति किल। ते एवम् अवदन्, भवान् अत्रैव एकं वृषभं कृते स्थगितः अस्ति चेत् तद् अस्माकं कृते सम्यक् न भवति किल इति ते पृष्टवान्। किमर्थमित्युक्ते एतत्तु वनप्रदेशः अस्ति, सिंहादयः वन्यमृगाः सन्ति। वन्यमृगाः सन्ति, हिंसप्राणिनः सन्ति। तत्कारणात् अस्माकं कृते क्लेशः भवितुम् अर्हति इति ते चिन्तितवान्। अपायाः अपि सन्ति, अन्यविधाः अपायाः अपि सन्ति। तत्कारणात् एतस्य वृषभस्य कृते सम्पूर्णमपि पूर्णं दीर्घम् अभवत् खलु। दीर्घम् आवश्यकं तत्र सम्पूर्णं తప్పులా చాలా ఇది నేను ఓపెన్ చేసాడు వర్డ్లో ఓపెన్ చేస్తే వేరుగాను ఇందులో వేరుగా వస్తుంది అనుకుంటా. సంపూర్ణమపి సమూహం కుతః ప్రాణసంకటే పతితవాన్. కుతః కుతః కిమర్థం కుతః అర్థం కిమర్థం ప్రాణసంకటే పాతితవాన్. వయం సర్వేభ్యः ప్రాణసంకటం భవిష్యతి, తత్కారణాత్ అత్ర స్థాతుం సమ్యక్ నాస్తి. ఇది వనప్రదేశమస్తి, సింహప్రాణినः बहवः सन्ति. वयम् अत्र बहुदिनं स्थापयामः चेत् किमपि प्रमादम् आगच्छेयुः. तत्कारणात् अत्र अधिकदिनं न स्थातुं सम्यक् न स्थातव्यं. तत्कारणात् अग्रे गच्छामः, किमपि चिन्तयतु इति प्रेरणा दत्तवन्तः. ते सः वणिकः, सः वणिकः. सो तत्र इति अत्र अर्थमस्ति. तदनन्तरं महोदय विषण्णः पदविवरणं करोतु महोदय. विषण्णः अद्य ता प्रत्ययः विषण्णः विषक्ता प्रत्ययमस्ति. उपसर्गपूर्वक सदधातोः क्तान्तः किल महोदय. स्थाप्रत्ययमस्ति, ताप्रत्ययमस्ति. विषण्णः जातः. विषण्णः इति एड्जेक्टिव् किल. जातः अतः स्थाप्रत्ययमस्ति. विषण्णः पुल्लिङ्गरूपमस्ति. स्थाप्रत्ययं नास्ति विषण्णः. विषण्णः एड्जेक्टिव् अस्ति. ताप्रत्ययमपि एड्जेक्टिव् भवितुम् अर्हति किल महोदय कर्तरिप्रयोगे. ताप्रत्ययं कथं वक्तुं शक्नुमः, क्रियारूपं वयसि वा. कर्तरिप्रयोगे विषण्णः विषण्णः धातुरूपशब्दमस्ति वा. यदा धातुरूपशब्दमस्ति चेदपि ताप्रत्ययं वक्तुं शक्नुमः. विषण्णः अर्थात् नामवाचकं भविष्यति खलु, एड्जेक्टिव् भविष्यति. न जानामि महोदय. विषण्णः एड्जेक्टिव् भविष्यति खलु. विषण्णः विषण्णः विषण्णं ताप्रत्ययं न आवश्यकम् अत्र. जातः एव ताप्रत्ययं. विषण्णः जातः. विषण्णः अत्र कर्म अस्ति, पुल्लिङ्गकर्म अस्ति इति शब्दरूपमेव. एड्जेक्टिव् अस्ति, विशेषणरूपम्. विषण्णः वर्धमानः जातः. विषण्णः वर्धमानः जातः. तत्कारणेन वर्धमानः विषण्णः जातः. अस्तु महोदय. तो विशेषणरूपमेव. ताप्रत्ययं नास्ति. ताप्रत्ययं कदा भविष्यति, यदा क्रियारूपमस्ति चेत्, धातुरूपमस्ति चेत्. धातुशब्दं किमस्ति तत्र.
नास्ति। अस्तु। जातः जातरूप जातः जातः इस् सप्रत्यय। जन्म धातुरूपमस्ति जा, महोदय। अत्र नास्ति। अस्तु अत्र महोदय, ताप्रत्ययं वक्तुं न शक्नुमः। अवगतं महोदय। ताप्रत्यये कृते किमपि कृदन्तप्रत्यये कृते धातुरूपं मूलम् आवश्यकम् आं महोदय। इति। हम्म, महोदय, तदनन्तरं तान्त्रिकं विशेषण अपि कर्तरी प्रयोगे भवितुम् अर्हति इति पुस्तके अस्ति किल महोदय? किमस्ति? अ, ताप्रत्ययं भवितुम् अर्हति, परन्तु मूल कथम् तस्य रचना कथं भवेत्? धातुरूपस्य आगमनम् आवश्यकम्। सद् धातुः अस्ति किल महोदय? सन्नः, सद् धातुः क्तान्तप्रत्यये सन्नः। परन्तु अत्र नास्ति। अस्तु अत्र महोदय, विशेषरूपमेव। अस्तु भवती तथैव चिन्तयति वा? अस्तु महोदय, तादृशं तदेव महोदय, अहमपि एवमेव चिन्तितवती। षन् विशेषणरूपं सन् प्रत्ययः ताप्रत्ययम् अभवत् इति। हा, सद् धातुः क्रियाविशेषणं खलु, क्तान्तप्रत्ययमेव क्रियाविशेषणं अत्र खलु। विशेषणरूपे। क्रियाविशेषणम् हा ओके, तथैवापि क्रियाविशेषणं वक्तुं शक्नुमः। हा, अत्र क्रियाविशेषणमस्ति, अस्तु महोदय। ताप्रत्ययं वक्तुं न शक्नुमः। हम्म, ओके, तथैव वक्तुं शक्नुमः, ताप्रत्ययं क्रियाविशेषणरूपेण कार्यं करोति, तथैवपि वक्तुं शक्नुमः स्यात्। अहमपि न जानामि सम्यक्, परन्तु सन् प्रत्ययं नीत्वा विषण्णः, सन् प्रत्ययं विषण्णः, सन् प्रत्ययं नीत्वा वक्तुं न शक्नुमः स्यात्। नास्ति इति चिन्तयामः, किञ्चित् पृच्छामः। तदैव यदि कुपितः सर्वत्र तदैव वक्तुं यदि शक्नुमः। कुपितः बालः इति वदामः मूलविशेषपदानि चेत्, यदा यदा तदैव वदति चेत् सर्वाणि विशेषणपदानि तथैव वक्तुं शक्नुमः। तदेव महोदय, एवमपि प्रयोगं कर्तुं शक्नुमः कर्तर्याम्। अर्थात् सन् प्रत्ययं स्वीकृत्य किमपि विशेषणपदस्य ताप्रत्ययम् इति वक्तुं शक्नुमः। अर्थात् सुन्दरः अर्थात् किम्? सुन्दरः सुन्दर सन् प्रत्ययं नास्ति वा तत्र? नास्ति किल महोदय? विषण्णः सन् प्रत्ययम् अस्ति वा अत्र इति सम्यक् जानाति वा भवती? विषण्णः इत्युक्ते सद् धातोः सन्नः इति किल महोदय? वि उपसर्गपूर्वक सद् धातोः विषण्णः इति भवति इति चिन्तितवती। इति सम्यक् अहमपि चिन्तयामि, सम्यक् एव स्यात्। अस्तु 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 महोदय, धन्यवादः। भवेत् भवेयुः भवेयुः। अस्तु, अग्रे गच्छामः। मूलं किमपि अन्यः कोऽपि वक्तुं चिन्तयति वा इति विषये? मूलं कः पठति? तदनन्तरं सुरेश बाबु महोदय आं महोदय, पठतु। नमस्कारः। नमस्कारः। तथैव वयं सम्भाषण आरम्भं कुर्मः। कथा सूत्रमस्ति अस्माकं कृते। किञ्चित् सम्भाषण आरम्भं कुर्मः चेत् अस्माकं सम्भाषण प्रतिपटिमा अभिवृद्धिवर्धनं भवेत्। अस्तु। आम् आं महोदय। न स्वल्पस्य कृते भूरि नाशयेन् मतिन्मारः नाशयेन् मतिमान् नारः नरः नरः मतिमान् प्लस् नरः मतिमान् मतिमान् नरः नारः नारः नास्ति, मतिमान् नरः नरः डुगागमसन्धि। बुद्धिमानः अर्थात् बुद्धिमान् मानवः। बुद्धिमान् मानवः। स्वल्पस्य भूरि नाशयेत् नाशयेन् मतिमान् नाशयेन् मतिमान् नारः नाशयेत् प्लस् मतिमान् नाशयेन् मतिमान्
नाशयेत् प्लस् मतिमान् मतिमान्। अग्रे अवगतं भविष्यति। न स्वल्पस्य कृते पठतु। न स्वल्पस्य कृते भूरि हम्म, मतिमान् नरः। एकदेवात्र पाण्डित्यं एकदेवात्र एकदेवात्र पाण्डित्यं यस्वल्पदा स्वल्पदा स्वल्पात् स्वल्पदात् भूरि भूरिरक्षणम्। स्वल्पात् भूरि। स्वल्पात् भूरिरक्षणम्। महोदय पदच्छेद। अत्र एतदेवत्र एतदेवात्र एतदेवत्र एतद् का का एतदेवात्र का महोदय न का न का नास्ति। ता एका ता एता एत एत एतदेव एतद् एतदेवात्र एतत् एव अत्र एतदेवात्र करेक्ट। एतदेवात्र। एतदेवात्र पाण्डित्यं हम्म। यस्व यत् यत् स्वल्पात् यत् भूरि स्वल्पात् भूरिरक्षणम्। यत् स्वल्पात् भूरि रक्षणं। भूरि अस्ति वा भूरि अस्ति वा गा भूरि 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 भवतु पदच्छेदं सम्यक् अस्ति। स्वल्पात् भूरि। डिटिपि दोषमस्ति। one ra is स्वल्पात् extra there. भूरिरक्षणं यत् स्वल्पात् भूरिरक्षणम् अस्तु। पुनः पदच्छेदः। अनुपमाजी पदच्छेदं पठतु। अनुपमाजी अस्तु महोदय। पठतु पदच्छेदः। न आरम्भं करोतु। पश्यति खलु। न स्वल्पस्य कृते भूरिनाश्येत् भूरिनाशयेत् भूरिनाशयेत् मतिमान् नरः। एतत् एव अत्र पाण्डित्यं यत् स्वल्पात् भूरिरक्षणम्। सरलमस्ति खलु। श्लोकं सरलमेव खलु। वक्तुं सरलमस्ति। शक्नोति वा? अर्थं वक्तुं शक्नोति वा? न महोदय। चिन्ता मास्तु। अन्वयः पठतु। मतिमान् नरः स्वल्पस्य कृते भूरि न नाशयेत्। स्वल्पात् भूरिरक्षणं यत् एतदेव अत्र पाण्डित्यम्। इदानीं वक्तुं शक्नोति वा? न महोदय। I will try महोदय। वदतु। मति शब्दस्य अर्थं मतिमान् बुद्धिमान् बुद्धिमान् मनुष्यः स्वल्पलाभकृते स्वल्पलाभकृते भूरि नष्टं न करोत्। भूरि नष्टं न करोत्। भूरि नष्टं न करोत् इति। मतिमान् नरः, मतिमान् प्लस् नरः, मतिमान् नरः बुद्धिमान् मनुष्यः स्वल्पस्य प्रयोजनं कृते अतिस्वल्पप्रयोजनं कृते स्वल्पस्य प्रयोजनं कृते बहुबुद्धिं न नाशयेत्। अधिकनष्टं भूरि अर्थात् अधिक अत्यन्त अधिक नष्टम् अधिकनष्टं न करोति इति। कोऽपि न करोति तथैव खलु। स्वल्पात् भूरिरक्षणं यत् एतदेव अत्र पाण्डित्यम्। स्वल्पस्य विनियोगं स्वल्पात् अर्थात् स्वल्पं नष्टं कृत्वा अधिकरक्षणं कर्तुं सूत्रमस्ति। बुद्धिमान् लक्षणं पाण्डित्यमस्ति, सूत्रमस्ति, नियममस्ति। स्वल्पात् अर्थात् स्वल्पनष्टात् अधिकरक्षणम् अधिकजनः कृते रक्षणं कर्तुं। किमर्थम् एकश्लोकं वयं पठितवन्तः कुत्र प्रवेशभागे
किं पठितवन्तः? कुलस्य कृते एकं त्यजेत्। आं महोदय। कुलस्यार्धम् एकं त्यजेत् खलु? महोदय ग्रामस्यार्धे कुलं त्यजेत्। कुलं त्यजेत् देशस्य जनपदार्थे कृते ग्रामं त्यजेत्। आत्मार्धे पृथिवीं त्यजेत् सर्वं त्यजेत् इति वयं पठितवन्तः खलु? आमां महोदय। महोदय पृथिवीं तत्सूत्रेण पुनः त्यजेत्। इत्र बहु सम्यक्, बहु सम्यक्। आमां। तथैव अत्र पुनः वदति स्वल्प नष्टं कृत्वा अधिकप्रयोजनं प्राप्नुवामः इति सूत्रं भवेयुः खलु? स्वल्पात् भूरिरक्षणं यत् एतत् एव अत्र पाण्डित्यं भविष्यति, पाण्डित्यं भवेत् इति वदति। कः वदति? वणिकजनः। वणिकजनः, सः वणिकजनः वदन्ति खलु? अस्तु, अग्रे अंजनीजी तात्पर्यं पठतु। अंजनीजी, हरि ओम् महोदये, अंजनी महोदये, अन्म्यूट् कर्तुं शक्नोति वा? पठामि वा महोदय? न, तथैव नास्ति। एकम् एकम् अग्रे गच्छामः। महोदय भवत्याः नाम किं? नर्मदा। राज्यलक्ष्मी। तदनन्तरं नर्मदा चन्नुपाटी अस्ति सीरियल् मध्ये। नर्मदा जी। आम्। हरि ओं महोदय, मम कण्ठं सम्यक् नास्ति महोदय। अहं श्रुतुं का वदति? नर्मदा। अस्तु अस्तु। सरोजिनी जी। आं महोदय नमस्ते। तात्पर्यं वर्धमान बुद्धिमान् मनुष्यः अल्पस्य कृते बहु ननाशयेत्। न नाशयेत्, न नाशयेत्। न नाशयेत्। स्वल्पस्य विनियोगेन अधिकस्य रक्षणं क्रियते। यत् अधिकस्य रक्षणं क्रियते यत् एतदेव अत्र पाण्डित्यम्। पुनः वक्तुं शक्नोति वा स्वीयवाक्येन? बुद्धिमान् मनुष्यः अल्पस्य कृते बहुनाशनं न कुर्यात्। स्वल्पस्य विनियोगेन अधिक लाभं अर्थं किम्? स्वल्प स्वल्पस्य विषये स्वल्पस्य नष्टं कृते नष्टं कृत्वा अधिकस्य रक्षणं क्रियते। अधिकरक्षणं कर्तुं सम्यक् सूत्रमस्ति। सम्यक् सूत्रमस्ति। इत्येव पाण्डित्यं भविष्यति। इत्येव पाण्डित्यं भविष्यति इति तथैव कर्तुमेव पाण्डित्यं भविष्यति। तथैव कर्तुमेव पाण्डित्यं भविष्यति। इत्येव पाण्डित्यं भविष्यति। इत्येव पाण्डित्यं भविष्यति। द्वे त्रीणि वाक्यानि वक्तुं शक्नुमः। कति वाक्यानि वक्तुं शक्नुमः तानि वाक्यानि वदामः। अस्तु। अस्तु महोदय। नेक्स्ट पद्मावती जी मूलं पठतु। जी पद्मावती, डॉक्टर जी पद्मावती। अधासौ तदा तदा तदधार्थ संजीवकस्य तद्धार्य तदाधार्य तदवधार्य अस्ति वा तत्र? तदवधार्य संजीवकस्य रक्षा पुषानि
रष्या तदवधार्य अस्ति वा तत्र ओके सञ्जीवकस्य मकारं लोपमस्ति अत्र वा लोपमस्ति रक्षा तदवधार्य सञ्जीवकस्य रक्षा पुरुषान् निरूप्य अशेषार्धं नीत्वा प्रस्थितः अधः महोदय पुरुषार्थ स्पेलिंग पुरुषार्थ पुरुषार्थमस्ति कुत्र अस्ति रक्षा उषा पुरुषा यत्र अत्र रकारं नास्ति रक्षा पुरुषा पुरुषान् रक्षा पुरुषात् अत्र रक्षा पुरुषान् निरूप्य शेषसार्धं पुरुषान् निरूप्य शेषसार्धं नीत्वा प्रस्थितः चिन्तयामि यदा दोषः भवति चेत् अस्माकं ज्ञानम् अधिकम् अभिवृद्धिः भवेत् वर्धनं भवेत् खलु एकः दोषः तथैव जानीमः अत्र दोषमस्ति तथैव न भवेयुः तथैव न लिखितम् इति अवगाहनं भवति खलु सो दोषः लिखितमेव उत्तममस्ति अथ रक्षा पुरुषा अपि बहु अपायम् अकारम् अति हलन्तमस्ति बह्वपायम् तत् वनं विदित्वा सञ्जीवकं परित्यज्य पृष्ठतो गत्वान्येत् सार्धवाहं मिथ्याहुः तत्र गत्वा अन्येज्युः तम् अस्ति अन्वेज्युः तं सार्धवाहं मिथ्युक्ताहुः स्वामिन् मृतोऽसौ सञ्जीवकः किमस्ति मृतः असौ अस्ति असौ सञ्जीवकः अस्माभिस्तु सार्धवाहस्याभीष्टम् इति इति मत्वा वह्नि ये क्या है सर वह्नि समझ में नहीं आ रहा है सर वह्निना संस्कृतः इति वह्निना संस्कृतः इति వహ్నినా సంస్కృతః ఇతి వహ్నియా అది వహ్నినా సార్ అగ్ని సంస్కారం అన్నట్టు వహ్నినా సంస్కృతః ఇతి వహ్నినా దిస్ ఇస్ రాంగ్ వహ్ని అంటే ఎర్త్ అని ఉందండి ఒక మీనింగ్
లేదంటే టెక్స్ట్ బుక్ లో వహ్నీనా అని ఉంది. నేను కళ్ళజోడు పెట్టి టైప్ చేయాలండి. కళ్ళజోడు పెట్టకుండా చేశాను, తప్పు చేశాను. ఇక్కడ నకారాలు వకారాలు తెలియకుండా రాత్రిపూట ఎప్పుడో 10కో 12కో చేస్తూ ఉంటాను. సో అర్ధరాత్రో కరోమి సత్సమయే కించిత్ తదైవ దోషాన్ని భవిష్యత్. అస్తు పునః పదచ్ఛేద పునః సమీకరణం कर्तुं समयः न मिलितं. तत्कारणात् अन्यः कोऽपि पठन्ति चेत् अहं प्रेषयामि खलु ग्रूप् माध्यमे. अन्यः कोऽपि पठित्वा अत्र दोषाः सन्ति चेत् दोषाः सन्ति इति मां किञ्चित् सूचयति चेत् भवतां पठितमपि भविष्यति, मम कृते अग्रे कार्यमपि कर्तुं शक्नुमः. महोदय किञ्चित् ग्रूप् मध्ये नास्ति किल? ग्रूप् मध्ये प्रेषितं नास्ति किल इदानीं? प्रेषितवान्, ग्रूप् मध्ये तर्स्डे प्रेषितवान्. ओ एवं वा, क्षम्यताम्, अहं न दृष्टवती प्रायः. ग्रूप् मध्ये तर्स्डे प्रेषितवान्. कोऽपि समयं दातुं शक्नोति चेत् किञ्चित् पठित्वा कुत्र कुत्र दोषाः सन्ति ते किञ्चित् सूचयन्तु. के वर्गे महोदय? कस्मिन् वर्गे? भवतः पठनमपि भविष्यति, मम कार्यकृते किञ्चित् सम्यक् अपि भविष्यति खलु. परिचयस्तरस्य वर्गे तु नास्ति महोदय, नास्ति इति चिन्तितवती. एकं पुस्तकं क्रीणातु, येन कोऽपि क्रेतुं शक्नोति. पुस्तकं क्रयणं कुर्वन्तु. अस्तु, अधिकमूल्यमपि नास्ति पुस्तकस्य कृते. किमस्ति, अर्धशतम् अति भविष्यति. अर्धशतं नास्ति, 50 अस्ति अत्र. सर पदच्छेदं पढो. पदच्छेदः महोदय लक्ष्मी कानपुर लक्ष्मी कानपुर. नमस्कार महोदय. पठतु. पदच्छेदः अथ असौ तत् अवधार्य सञ्जीवकस्य रक्षापुरुषान् निरूप्य अशेषसार्थं नीत्वा प्रस्थितः. अथ रक्षापुरुषाः अपि बहवपायं तत् वनं विदित्वा सञ्जीविकं परित्यज्य पृष्ठतः गत्वा अन्ये दयुः तं सार्तवाहं मिथ्या अहुः. स्वामिन्, मृतः असौ सञ्जीविकः, अस्माभिः तु सार्तवाहस्य अभीष्टः. सञ्जीवकः मृतः असौ सञ्जीवकः, अस्माभिः तु सार्तवाहस्य अभीष्टः इति मत्वा वह्निना न आचार्य वह्निना संस्कृतः इति तत् श्रुत्वा महोदय तत्र असाभिः वा अस्माभिः वा? कुत्र यत्र मृतः असौ सञ्जीवकः, अस्माभिः तु वा इति पृच्छामि महोदय. अस्माभिः न अस्माभिः सञ्जीविकः अनन्तरम् अस्माभिः. अस्माभिः नास्ति वा इति. अस्माभिः एकवारं असौ पुनः पठामि वा आचार्य? असौ सञ्जीवकः, अस्माभिः सम्यक् अस्ति. ओके. अस्माभिः तु मृतः असौ सञ्जीवकः. मृतः सञ्जीवकः अत्र एकः फुल् स्टाप् अस्ति. सञ्जीवकः अस्माभिः अस्ति अत्र.
अस्माभिः तु सार्धवाहस्य अस्माभिः तु सार्धवाहस्य अभीष्टः सः इति मत्वा इति मत्वा वह्निना वह्निना संस्कृतः इति वह्निना वह्निना संस्कृतः इति इति किम् तदनन्तरं तत् श्रुत्वा तात्पर्यं तत् श्रुत्वा तत् श्रुत्वा सार्धवाहः कृतज्ञतया स्नेहार्द्रहृदयः तस्य औधिर्वदेहिकक्रियाः वृषोत्सर्गादिकः सर्वाः चकार तदनन्तरं कः भवतः अलिपुराल राजलक्ष्मी गाరు आं महोदय नमस्कारः तात्पर्यं नमस्ते महोदय तात्पर्यं वर्धमानकः तेषां वचनं श्रुत्वा तत् सत्यमिति चिन्तितवान् तत्र वर्धमानः एकवचनं श्रुत्वा तदनन्तरं ఇది सम्यक् नास्ति खलु वर्धमानः तेषां वचनं श्रुत्वा तत् सत्यमिति चिन्तितवान् अतः सञ्जीवकस्य रक्षणाय सञ्जीवकस्य इति अपि सञ्जीवकस्य रक्षणाय काञ्चित् रक्षापुरुषान् नियोज्य सर्वमपि वणिक्स्वमोहं स्वीकृत्य ततः प्रस्थितवान् च अतः तत्र स्थिताः रक्षापुरुषाः अस्मिन् वने बहवः अपायाः सन्ति अत्र अवस्थानं नोचितम् अवस्थानं नोचितम् इति नः प्लस् उचितं नोचितम् इति मत्वा सञ्जीविकं तत्रैव परित्यज्य दीर्घं बडिकी मात्र महोदय सञ्जीवकं तत्रैव परित्यज्य अनन्तरदिने वर्धमानकस्य समीपं गताः तम् उद्दिश्य स्वामिन् सः वृषभः सञ्जीवकः मृतः वयं तु भवान् तस्य अग्निसंस्कारम् इच्छति इति मत्वा भगिनी एकवारं म्यूट् करोतु ఎవరు చదువుతున్నారు మీట్లోకి వెళ్ళండి ప్లీజ్ పేర్ల గారు చదువుతున్నారు అమ్మా మ్యూట్లోకి వెళ్ళి చదవండి చదవమ్మా తం నిర్వితర్వంతః इति निर्वर्तितवन्तः इति अवदन् सो किम् अवगाहना अस्ति का अवगाहना अस्ति किम् अवगाहनमस्ति किञ्चित् अवगाहना ఏమర్థమైంది మీకు అదే వర్ధమానః తేషాం అంటే వచనం చెప్తూ ఉన్నాడు శృత్వా వినమని శృత్వా
एतत् वाक्यं श्रुत्वा अहं बहु चिन्तयति अथ तत्र स्थिताः रक्षापुरुषाः अस्मिन् वने बहवः अपायाः अन्ते वनमध्ये अपायाः पुरुषाः अस्ति तर्हि पुनः वदतु किं वदति पुनः वदतु वर्धमानः वचनम् इति वदति वर्धमानकः इति वदति का वदति वचनं श्रुत्वा तत् सत्यमिति चिन्तितवान् अतः सञ्जीवकस्य रक्षणाय कांक्षित् कः कांक्षित् रक्षापुरुषान् काञ्चित् रक्षापुरुषान् 2 या 3 4 किमपि रक्षापुरुषान् नियोजितवान् सर्वमपि इति सर्वमपि वणिक्समूहः अर्थात् सर्वजन वणिक्समूहः ततः तदनन्तरं प्रस्थितवान् कृतवान् तत्र अग्रे प्रयाणं कृतवान् तत्र स्थिताः रक्षणपुरुषाः अस्ति आसन् आसन् वनमध्ये बहवः अपायाः सन्ति तत्र वर्धमानः चिन्तयति वनमध्ये बहवः पुरुषाः सन्ति अत्र अवस्थानं नोचितं तत्र स्थातुं न उचितम् अत्र किमर्थं वनमध्ये के चिन्तितवन्तः रक्षापुरुषाः चिन्तितवन्तः इति मत्वा सञ्जीवकम् अधिकसमयं तत्र स्थातुं सम्यक् नास्ति किमपि दोषाः किमपि कष्टाः भविष्यन्ति अधिक सिंहशार्दूलाः भविष्यन्ति तत्कारणात् भीतिः प्राप्तवन्तः ते उपसर्ग ते किं चिन्तितवन्तः अत्र स्थातुं न उचितम् इति चिन्तितवन्तः अनन्तरदिने वर्धमानकस्य समीपं गताः किमर्थं सर्वेपि ते गतवन्तः ते रक्षणपुरुषाः गतवन्तः तं उद्दिश्य वर्धमानकम् उद्दिश्य उक्तवन्तः वृषभः सञ्जीवकः हे स्वामिन् सम्बोधनं तम् उद्दिश्य हे स्वामिन् सः वृषभः सञ्जीवकः मृतः वयं तु भवान् मीरु तस्य अग्नि संस्कारम् इच्छति అంటే किन्तु अग्नि संस्कारम् इच्छति इति मत्वा अग्निसंस्कारं किं दानकार्यक्रमम् इच्छति मत्वा तं निर्वर्तितवन्तः दानकार्यमपि वयं कृतवन्तः इति उक्तवन्तः परन्तु कृतवन्तः वा ते कृतवन्तः वा दानकार्यं कृतवन्तः वा न कृतवन्तः तत्रैव त्यक्त्वा गतवन्तः सञ्जीवकं तत्रैव त्यक्त्वा तत्रैव प्रत्यज्य इति पश्यतु इति मत्वा उचितम् अत्र स्थातुं न उचितम् अत्र अवस्थानं नोचितम् इति अर्थात् तत्र वने
तत्र वने स्थातुं न उचितम् इति चिन्तितवन्तः। के चिन्तितवन्तः? रक्षणपुरुषाः चिन्तितवन्तः। रक्षण वर्धमानः किं कृतवान्? इतः पूर्वं वर्धमानकः तेषां रक्षणपुरुषान् नियोजितः। प्रथमं दोषितः सहजनाः जनानां वचनानि श्रुत्वा इति सम्यक् इति चिन्तितवान्। तथैव सम्यक् इति सत्यमेव, अत्र अधिक नष्टं भवेयुः, अत्र न स्थातुं सम्यक् नास्ति, अत्र स्थातुं चेत् सिंहः शार्दूलः कोऽपि आगच्छति, अस्माकं कृते न अधिकनष्टं भविष्यति इति चिन्तितवान्। ततः सः अपि चिन्तितवान्, आमोदं कृतवान्। भवन्तः सम्यक् वदन्ति, अत्र स्थातुं सम्यक् नास्ति, सो वयं गच्छामः इति तेषां प्रति सम्पर्कं कृत्वा अङ्गीकारं कृतवान्। आम् आम् इति गच्छामः इति उक्तवान्। उक्त्वा किं कृतवान्? सञ्जीवकस्य किमपि रक्षणं कर्तुम् आवश्यकं खलु? सञ्जीवकः न मृतः तत्समये, सञ्जीवकः न मृतः, किमपि रक्षणं कर्तुम् आवश्यकं खलु? किं कृतवान्? केचन रक्षणपुरुषाः तत्र नियोजितवान्। भवन्तु भूत्वा तस्य रक्षणं कुर्वन्तु, यदि रक्षणम् अस्ति चेत् आनयतु, पृष्ठतः आनयतु ताम् इति उक्त्वा ते गतवन्तः। ते सर्वे गतवन्तः। ते सर्वे सर्वमपि वणिक् समूहं स्वीकृत्य अग्रे गतवान्। कः? वर्धमानकः अग्रे प्रयाणं कृतवान्, प्रस्थितवान् अर्थात् प्रयाणम् आरम्भं कृतवान्, प्रयाणं कृतवान्, प्रस्थितवान्, भूतकालमेव प्रयाणं कृतवान्। सो तत्र अतः तदनन्तरं किम् अभवत्? तदनन्तरं तत्र रक्षणपुरुषाः आसन्। ते किञ्चित् समयं दृष्टवान्, तदनन्तरं चिन्तितवान्, अत्र वयमपि किमर्थम् आपदे बहवः उपायाः सन्ति, अस्मिन् वने बहवः अपायाः भवन्ति इति सः ते अपि चिन्तितवन्तः। ते चिन्तित्वा अत्र अवस्थानम् अर्थात् अत्र स्थातुं न उचितं, नोचितं अर्थात् न उचितं मत्वा अर्थात् मत्वार्थात् इति चिन्तित्वा, तथैव चिन्तित्वा, इति न उचितम् इति तथैव चिन्तित्वा, मत्वार्थात् किं? मत्वा मीन्स् मनसि चिन्तित्वा, मत्वार्थात् मनसि चिन्तित्वा सञ्जीवकं चिन्तितवन्तः, मनसि चिन्तितवन्तः, आलोचनं कृतवन्तः, तथैव आलोचनं कृतवन्तः। अत्र बहवः अपायाः भवन्ति, अत्र स्थातुं सम्यक् नास्ति, वयमपि अतः प्रस्थानं कुर्मः इति चिन्तितवन्तः। इति चिन्तित्वा किं कृतवन्तः? सञ्जीवनीं परित्यज्य सञ्जीवकं वृषं तत्रैव, सञ्जीवकः न मृतः, सञ्जीवकः इतोपि तत्र जीवितः एव, सञ्जीवकः जीवितः एव, वृषभः जीवितः एव, न मृतः। तथापि सञ्जीवकं तत्र एव त्यक्तवन्तः, तत्रैव त्यक्त्वा अनन्तरदिने अन्यज्युः अर्थात् किम्? अनन्तरदिने, नेक्स्ट् डे अन्यज्युः मीन्स् नेक्स्ट् डे। अद्य त्यक्त्वा वर्धमानः गतवान्, अनन्तरदिने नेक्स्ट् डे एव ते अपि गतवन्तः। अनन्तरदिने वर्धमानस्य समीपं ते अपि गतवन्तः। तदनन्तरं किम् अभवत्? तत्र उक्तवन्तः अपि,
तं किञ्चित् प्रसन्नं कर्तुम् आवश्यकं खलु किमर्थम् आगतवान् इति वर्धमानकस्य समीपं पदं दर्शयेत् तत्कारणात् किञ्चित् कथा सृजितवन्तः अतः अबद्धम् वक्तवन्तः अबद्धम् उक्तवन्तः उक्तवान् वा? असत्यान् उक्तवन्तः सत्यवाक्यम् असत्यं सत्यम् वाक्यम् अवदत् उक्तवान् उक्तवन्तः अवदत् एकः नास्ति बहवः अस्ति उक्तवन्तः किम् उक्तवन्तः सः सञ्जीवकः मृतः तस्य अग्निकार्यं करोति चेत् कर्तुं भवान् चिन्तयति मृतः कृते तदेव चित्तं न सम्यक् नास्ति खलु पुत्रसमानः अस्ति खलु तत्कारणेन किं चिन्तयति कोऽपि स्वामिनः तत्र अग्निकार्यं कर्तुं चिन्तयति खलु भवान् तस्य पुत्रसमानसञ्जीवकः अग्निकार्यं कर्तुम् इच्छन्ति कारणम् अग्निकार्यमपि अहं कृतवन्तः अर्थात् सम्यक् कोऽपि आशा नास्ति सञ्जीवकः तत्र अस्ति इति कोऽपि आशा एव नास्ति पुनः पृष्ठः कर्तुम् आवश्यकमपि नास्ति इति समाप्तं कृतवन्तः चाप्टर् क्लोस् नो एविडेन्स् अग्निकार्यमपि कृतवन्तः इति निर्वर्तितवन्तः अर्थात् किं निर्वर्तितवन्तः अर्थात् सम्यक् कृतवन्तः वयं सम्यक् कृतवन्तः अग्निकार्यं सम्यक् कृतवन्तः चिन्ता मास्तु अग्रे गच्छामः इति उक्तवान् इति अवदन् तदनन्तरं किम् अभवत् ततः तत् अग्नि आकर्षितवन्तः अर्थात् श्रुतवन्तः आकर्णितः अर्थात् श्रुतवान् वर्धमानकस्य हृदयं कृतज्ञतया आर्द्रम् अभवत् किमर्थं कृतज्ञता अग्निकार्यमपि कृतवन्तः सम्यक् कार्यं कृतवन्तः खलु तत्कारणात् कृतज्ञताभावेन आर्द्रम् अभवत् तस्य हृदयम् आर्द्रम् अभवत् किम् आर्द्रमभवत् अर्थात् किं द्रवीभूतम् अभवत् द्रवीभूतम् अर्थात् किं करुणा उत्पन्न दया उत्पन्नः अभवत् महोदय दयार्धहृदयम् अभवत् करुणाहृदयम् अभवत् किञ्चित् सन्तोषम् आर्द्रं सन्तोषं किमस्ति किमर्थं सम्यक् कार्यं कृतः इति सन्तृप्तरूपेण कृतज्ञतारूपेण बहवः भावाः सन्ति तत्र सञ्जीवकस्य कृते कृतज्ञता परिजनस्य कृते कृतज्ञता सर्वमपि तत्र अस्ति तत्कारणात् किञ्चित् आर्द्रः अभवत् उद्वेगः ఎమోషనల్ అంటారు కదా ఎమోషనः अभवत् उद्वेगः अभवत् सः कः वर्धमानकः उद्वेगः अभवत् तदनन्तरं किं कृतवान् सः तत्रैव तस्य तत्र कुत्र यत्र एतत् विषयम् अभवत् तत्र एव तत् नगरे एव तत् प्रदेशे एव तस्य सर्गाधिकाः अर्थात् तत् अनन्तरं कार्यक्रमं भवति खलु तर्पणं वगैरह दातुम् आवश्यकं खलु कार्यं कर्तुम् आवश्यकं औदार्य और्ध्वदेहिकक्रियाः अर्थात् किं पितृकार्याणि पिण्डप्रदानं
तथैव तर्पणम् एतानि कार्याणि वयं कुर्मः खलु। तानि कार्याणि सः कृतवान्, पुत्रसमानः खलु आमाम् इति अर्थात् किम् एतत् विषयं तथैव किमर्थम् अत्र विष्णुशर्मा लिखितवान् एतानि विषयानि? निष्ठा अभवत्। सदाचारं किमस्ति, अस्माकं सदाचारं किमस्ति तस्य राजपुत्राणां कृते उक्तवान्। तथैव कर्तुम् आवश्यकं। कोऽपि मनुष्यः मरणं भवेत् चेत् तथैव कर्तुम् आवश्यकम्। एतानि विषयानि एकविषय कथारूपेण उक्तवान्। कृते एतानि विषयानि अवगाहना करोति सः विष्णुशर्मा। तत्कारणात् कथारूपेण नीतिवाक्यानि, सदाचारविषयानि, व्यावहारिकसम्बन्धितविषयानि, वाणिज्यविषयानि, कति विषयानि उक्तवान् भवन्तु पश्यन्तु। प्रथमं वाणिज्यविषयानि उक्तवान्। के वाणिज्यानि सम्यक् अस्ति इति उक्तवान्। तदनन्तरं किं वाणिज्यं कथं कर्तुं शक्नुमः, न कर्तुं शक्नुमः, किमर्थं न कर्तुं शक्नुमः इति उक्तवान्। तदनन्तरं कथं गच्छामः, के कथं मैनेजमेंट, एकः गच्छति वा, सर्वं समीकृत्वा गच्छति वा, सो एकः न गन्तुम् आवश्यकं, सर्वे मिलित्वा गन्तुम् आवश्यकं। तत्समये प्रयाणमपि दुर्लभं खलु। एकः न गन्तुं सम्यक् नास्ति। सर्वे वणिक्जनः मिलित्वा गतवन्तः। सो वणिक्जनः मिलित्वा गतवन्तः। तत्र कथं गतवन्तः, किञ्चित् अत्र वस्तूनि स्वीकृतवन्तः। अत्र वस्तु स्वीकृत्य तत्र तत् क्रयतु, क्रयणं करोतु, तत्र विक्रयणं करोतु, तत्र वस्तु आनीय अत्र विक्रयणं करोतु इति मत्वा तथैव कार्यक्रमं वयं कर्तुम् आवश्यकं। बिजनेस् तथैव भवति इति अपि सूचितवान् खलु। तेषां कृते बिजनेस् कथं भवति, व्यावहारिकजनस्य व्यापारं कथं भवति, व्यवसायं कथं भवति इति सः सूचितवान् खलु। इतोपि किं सूचितवान्, अस्माकं परिजनः कथं द्रष्टुं आवश्यकं। परिजनस्य कृते यथैव वृषभकृते अपि अत्र दया प्रदर्शयति, अस्माकं सेवकः कृते दया दर्शयितुम् आवश्यकं खलु। आं महोदय। इत्यपि राजपुत्रान् कृते उक्तवान्, सूचितवान्। तथैव बिहेवियर् तथैव भवेत्, तथैव चिन्तनं भवेत्। अस्माकं जनकृते, अस्माकं परिजनकृते तथैव चिन्तनं भवेयुः इति सूचितवान् पुत्रान् कृते। एतानि विषयानि सर्वाणि विष्णुशर्मा कथारूपेण अत्यन्त उत्साहकरूपेण अत्यन्त नियमनिष्ठ सदाचारविषयानि सूचयति इति वयं ज्ञातुम् आवश्यकम् अत्र खलु। अग्रे गच्छामः। मूलम् इदानीं पुनः आरम्भं कुर्मः। सम्यक् अभवत् खलु, लिस्ट् इव इति चालं ओके। शारदा भवतः पुनः मूलभागं भवति आरम्भं करोतु। सञ्जीवकः उपायुः शेषतः यमुना सलिलमित्रैः मिश्रैः शिशिरतरवातै आप्यायित शरीरः कथञ्चित् कथञ्चिदपि उत्थाय सन्देहः चेत् अतः पदच्छेदः कति खलु। यदि मूलं
यदा यदा मूलं पठामः तत्समये किञ्चित् कष्टमस्ति चेत् अतः पदच्छेदः भवति। पदच्छेदे एकवारं दृष्ट्वा पुनः अग्रे गच्छतु। कथञ्चित् अप्युत्थाय यमुना मुपपेदे तत्र मरकतसदृशानि बालतृणाग्राणि मक्ष्यन्कति पयैरहो मक्ष्यन्तकति पयैः होमिर्हर्वृषभः वृषभः करेक्ट सम्यक् एव। तीन ककुद्यान् बलवांश्च संवृत्तः प्रत्ययः वाल्मीक शिखराग्राणि शृङ्गाभ्यां विदारयन् गर्जमान आस्ते शृङ्गाभ्यां विदारयन् गर्जमान आस्ते। विदारयन् गर्जमान आस्ते। सरोजिनी जी पुनः मूलं भवती अपि पठतु एकवारं। सरोजिनी पदच्छेदम् आचार्य मूलं पठतु। मूलमा पदच्छेदम् मूलं पुनः पठतु एकवारं। शेषतया संजीवकोऽप्यायुषोषतया संजीवकः आयुः उपशेषतया आयुः अस्ति आयुः शेषतया यमुना सलिलमिश्रैः यमुना सलिलमिश्रैः व्याप्यायिता शरीरः वातैः अप्यायति वातैराप्यायित शरीरः आप्यायित शिशिर तरावतैः शिशिरतर भवितुम् अर्हति प्रायः महोदय। शिशिरतर अस्ति शिशिरतर अस्ति नास्ति तत्कारणात् भवती पठितुं किञ्चित् दोषः भविष्यति। शिशिरतर आवश्यकमत्र शिशिरतरावतैः शिशिरतरावतैः अपि इति शरीरः कथञ्चिदपि आप्याय इति अस्ति महोदय। कथञ्चिदप्य अर्थात् आप्यायित अत्र कथञ्चित् उद्धाय त्रीणि अस्ति। कथञ्चित् अपि उत्थाय यमुना तट मुपपेदे यमुना तटमुपपेदे तत्र मरकत सदृशानि बाल तृणाग्राणि बालतृणाग्राणि अर्थात् लेत पच्चिकलु లేత గడ్డి తెల్లటి లేత పచ్చగడ్డి ఉంటుంది కదా అది బాలతృణ అగ్రాణి అర్థాత్ పైది బాలతృణ అగ్రాణి
భక్ష్యం కతి భక్ష్యం కతి భక్ష్యం పయైః కతి పయైర పయైః అహోభిః అహో ఆహోభిః అహోభిః వృషభః వృషభ అహోభిః ఇవ వృషభः హర అహోభిః హర వృషభः అహోభిః महोदय तत्र हो नास्ति हरवृषभः कतिपयैः अहोभिः కటి किञ्चित् दोषमस्ति तत्र भक्षयन् कतिपयैः अहोभिः इति हो नास्ति भक्षयन् पयैः पयैः अभिः अहोभिः अहोभिः हो मिस् కతిపయైః అహోభిః अहोभिः आवश्यकं तत्र हरवृषभः अहोभिः अर्थात् डेस् सो मेनि अग्रे डेस् पदच्छेदे अस्ति महोदय अत्र एवम् अहोभिः नीचात् अहोभिः अस्ति अकारम् अत्र नास्ति तत्कारणात् पठितुं किञ्चित् दुर्लभम् अभवत् అంతే అదే अहोभिः अहोभिः इव पीनः ककुद ककुद्मान् बलवान् ककुट्मान् बलवान् च संवृतः इति अपि दोषमस्ति नास्ति सम्यक् नास्ति सः నేను ఇన్ని తప్పులు చేయలేదు ఇది సంవృత్తః వర్డ్ ఫైల్ ఓపెన్ సురేష్ గారు గురుగారు వర్డ్ ఫైల్ ఓపెన్ చేస్తే ఇలా తప్పులు వస్తాయా కొన్నిసార్లు రావచ్చు గురుగారు ఇది లిపి దాని అంతటా అదే తీసుకుంటాం వస్తే వస్తాయా వస్తాయి కొన్నిసార్లు ఆ లిపి కనుక వదిలేసారంటే హాని వదిలేసి ఉండొచ్చు కానీ ఈ హకారం నేను చేయలేదే హకారం విసర్గే పెట్టాను అక్కడ నేను మహోదయ ఈ మనకి తెలుగు కీబోర్డ్ కి యాపిల్ కీబోర్డ్ కి తేడా ఉంటుంది కదా సేవ్ చేసేటప్పుడు కొంచెం తేడా ఉంటుంది మహోదయ సేవ్ చేస్తూ ఉండాలి పదానికి టైప్ చేసేటప్పుడు ఓపెన్ అక్కడ చేయాలి వేరే పదం వర్డ్ లో ఉన్న పదాన్ని తీసేసుకుంటుంది వర్డ్ లో సెట్టింగ్స్ కి వెళ్ళేసి ఆటో సేవ్ లో పెట్టేసుకోండి గురువు గారు వాళ్ళలో ఎప్పుడు చేయకూడదండి డిటిపిలో చెయ్యాలి అది నేను వాళ్ళలో చేస్తే మిస్టేక్స్ వస్తాయి దోషాలు చూసావా ఆ దోషాలు మళ్ళీ నేను వెళ్ళి చూస్తే లేవు అక్కడ ఇక్కడ దీంట్లో షేర్ చేసినప్పుడేమో తప్పు వస్తుంది మహోదయ ఏక నిమిషం పేజ్ మేకర్ లో చేయండి మహోదయ పేజ్ మేకర్ లో అయితే గనక మీకు మిస్టేక్స్ మీరు సరి చేసినా కూడా అవి సేవ్ చేసి ఉంటాయి కాబట్టి అవి మళ్ళీ మిస్టేక్ రావు పేజ్ మేకర్ ఎలా చేయాలి నాకు తెలియదే ప్రాబ్లం అంటే డిటిపి డౌన్లోడ్ చేసుకుంటే కనుక పేజ్ మేకర్ అనే వర్డ్ అది ఉంటుంది దానిలో మనకి యాపిల్ కీబోర్డ్ అయితే బాగా ఇబ్బంది ఉండదు చేయట్లేదు కుదరట్లేదు ఓకే నేర్చుకోవాలి ఇప్పుడు మళ్ళీ ఈ వయసులో ఓకే మనం కంప్యూటర్ కూడా నేర్చుకోవాలి ఇప్పుడు ఏమండి మనం కంప్యూటర్లు ఫోన్లు వీటిలో ఇవన్నీ కూడా నేర్చుకోవాలి పేజ్ మేకర్లు ఇవన్నీ ఎక్కడ వర్డ్ కన్నా నేర్చుకోవాలి పేజ్ మేకర్ ఈజీ అండి నిజమే కరెక్టే పేజ్ మేకర్ డౌన్లోడ్ చేసుకోవాలి ఇప్పుడు అంతేనా మీరు చెప్పేది అవునండి పేజ్ మేకర్ డౌన్లోడ్ చేసుకుని దాంట్లో స్టార్ట్ చేయాలి అలా చేస్తే అప్పుడు దానిలో తప్పదు మనకి అలాగే హిందీ ఉంటుంది కీబోర్డ్ ఉంటుంది మహోదయ ఈ హిందీది మనకి అంటే తర్జమా నేను ఏం చేసుకుంటే చేస్తున్నానంటే కనుక లెక్సికాన్ అని ఒకటి ఉంది నా దగ్గర దాంట్లో టైప్ చేసేసి కాపీ చేసి ఇక్కడ పేస్ట్ చేస్తున్నా వర్డ్ ఫైల్లో అలా అయితే మిస్టేక్స్ వస్తాయి మహోదయ అవి నా వర్డ్ ఫైల్ ఓపెన్ చేస్తే కరెక్ట్గానే వస్తుంది ఇప్పుడు ఈ హా ఉందనుకోండి ఈ హా నా వర్డ్ ఫైల్లో విసర్గా కనిపిస్తుంది ఇక్కడ హా కనిపిస్తుంది ఇక్కడ లేదా నేను తప్పు చేసి ఉండొచ్చు కూడా నేను చెప్పడం కూడా కష్టమే ఓకే చూస్తాను మళ్ళీ చూస్తాను మనకి కీబోర్డ్ మారే కొద్దీ అక్షరాలు మారిపోతాయి మహోదయ ఇవి మారిపోతాయి అవును ఇక్కడ హలంత మనం ఇచ్చారండి చూసేదేమో విసర్గ బుక్ లో దేవనాగరి లిపి కానీ అది తీసుకుంటేదేమో హిందీ తీసుకుంటుంది హిందీకి దేవనాగరి లిపికి తేడా ఉంటుంది కదా సాంస్క్రిట్ కి దేవనాగరి ఇది నేను చేసిన దేవనాగరియే కానీ అది తీసుకునే విధానం తేడా పడుతుంది తీసుకునే విధానంలో తేడా వస్తుంది కరెక్ట్ ఓకే సరే
ప్రత్యహం వాల్మీక శిఖరా ప్రత్యహం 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 వాల్మీక శిఖరాగ్రాణి చదవండి చదవండి. శిఖరాగ్రాణి శిఖరాగ్రాణి అది శిఖరాగ్రాణి కాదు శిఖరాగ్రాణి శిఖరాగ్రాణి ఇది కూడా తప్పే. శిఖరాగ్రాణి ఎంత నేను తప్పులే అనుకుంటా ఇవన్నీ నా తప్పు. శృంగభ్యాం విదారయన్ ఆస్తే ఆస్తే అస్తు. నెక్స్ట్ ఎవరు? అహం ప్రయత్నం కరోమి మహోదయ. పదవిచ్ఛేదన. ఎవరు? అంజని. అంజని గారా? ఇందా చేయలేదు కదా, చెప్పండి. సంజీవకః అపి ఆయుః శేషతయా యమునా సలిలమిశ్రైః శిశిరతరవాతైః ఆప్యాయిత శరీరః కథాంచిత్ అపి ఉత్థాయ యమునా తటం కథంచిత్ నాస్తి కథంచిత్ ఉత్థాయ యమునా తటం ఉపపేదే తత్ర మరకత సగ్రాసాని బాళతృణగ్రాణి మరకత సగ్రాసాని నుందెమ్మ సగ్రాసాని సదృశాని మరకత సదృశాని మరకత సదృశాని తప్పు. బాళతృణగ్రాణి ఇక్కడ కూడా చెప్పరు మహోదయ. భక్ష్యాన్ భక్ష్యన్ ఇది కూడా తప్పు. భక్ష్యన్ కాదు, భక్ష్యన్ కతిపయైః భక్ష్యన్ కతిపయైః అహోభిః హరవృషభః ఇవ పీనః కుకుదామాన్ బలవాన్ చ సంవృతః. కకుదామాన్ బలవాన్ చ సంవృతః. దమాన్ కాదు, దాకిన మావుతు కకుద్మాన్. కకుద్మాన దాకింద దా ప్లస్ దాకింద మావుతు కకుద్మాన్. కకుద్మాన్ బలవాన్ చ సంవృతః. సంవృత్తః ఇతి సంవృత్తః అక్కడ అదేది ప్రత్యాహం సంవృత్తః. ప్రత్యాహం వాల్మీక శిశిరగ్రాణి శిఖరాగ్రాణి శృంగాభ్యాం విదారయన్ గర్జమానః ఆస్తే. గర్జమానः ఆస్తే. అర్థం కిమస్తి? పునః एकवारं वदामः. సంజీవకः अपि ఆయుః శేషతయా సంజీవకः अपि ఆయుః శేషతయా యమునా సలిలమిశ్రైః శిశిరతరవాతైః अपि ఆయుత శరీరः కథంచిత్ అపి ఉత్థాయ యమునా ఉపపేదే. అంటే తత్ర మరకత సదృశాని బాళతృణాగ్రాణి భక్ష్యన్ కతిపయైః అహోభిః
अहोभिः हरवृषभार्थात् हरवृषभः శివస్య వృషభ. हरवृषभः అంటే నందిలాగా తయారైంది బలంగా. शिवस्य वृषभः వృషభ ఇవ హర इव వృషభ ఇవ शिवस्य वृषभः इव इव पीनः పీనః అర్థాత్ शिवस्य वृषभः पीनः పీనః అర్థాత్ కిం? పీనః అంటే ఏంది గురువు గారు? పీనః అర్థాత్ తాగడం అర్థాత్ బాగా బలిష్టంగా హెల్దీ పీనః అర్థాత్ కిం? ఉండడం మస్క్యులర్ థిన్ పీన పీనः అంటే తిన్నా Fat, sir. Pina means fat. ఎండబట్టింది బాగా. స్థూలః. పీనః అర్థాత్ Stola. Yeah. స్థూలః. స్థూలः స్థూలః. పీనః అర్థాత్ స్థూలः. పీనః కకుద్మాన్ కకుద్మాన్ బలవాన్ చ మాంసల బలవాన్ చ కకుద్మాన్ బలవాన్ చ బలవాన్ చ ప్రత్యహం వాల్మీకి శరీర వాల్మీక శిఖరాగ్రాణి. వాల్మీక శిఖరగ్రాణి అర్థం ఏంటి? పుట్టలు పుట్టలు. శిఖరాగ్రాణి వాల్మీక శిఖరాగ్రాణి శృంగాభ్యాం. శృంగాభ్యాం అంటే కొమ్ములతో శృంగాభ్యాం విదారయన్ అర్థాత్ విదారయన్ గజ్జమానః ఆస్తే. సో బలం ఇచ్చేసి దానికి బాగా బలం ఎక్కువయ్యి ఏం చేసింది? బాగా చేమల పుట్టల్ని లేపేసి అరుస్తాం. అది ఇప్పుడు తాత్పర్యం. ఎవరు నెక్స్ట్? ఎవరు? సరోజిని గారు చదువుతారా? ఎవరు చదువుతారు? సరోజిని చదివిస్తారా? ఎవరు? లక్ష్మి గారు. లక్ష్మి ఖానాపూర్ గారు చదువుతాను. సంజీవికస్య ఆయుః న సమాప్తమాసీత్ అతః సహ సమాప్తమాసీత్ అంటే నా సమాప్తమాసీత్ అర్థమైంది. అతః సహ న మృతః యమునా జలేన మిశ్రితాః శీతలాః వాయవః యదా తదుపరి అవహత్ తదా తైః తస్య శరీరం సంతర్పితం సంవర్ధితం చ అభూత్. అవహన్ తదుపరి అవహన్ తదుపరి ఆహ్వన్. ఓకే. యదా తదుపరి ఆహ్వన్ తదా తైః తస్య శరీరం సంతర్పితం సంవర్ధితం చ అభూత్. సహ కథంచిత్ తతః ఉత్థాయ యమునానద్యాః తీరం ప్రాప్తవాన్. తత్ర బాలతృణాని సమ్యక్ ప్రవృద్ధాని ఆసన్. తేషాం అగ్రభాగాః మరకతమణ్యః ఇవ శోభతే స్మ. మరకతమణ్యాః మరకతమణయः ఇవ శోభతే స్మ. సహ తాన్ ఏవ ఖాదన్ కైశ్చిదేవ దినే శోభంతే బహువచనం. శోభంతే స్మ. సహ మరకతమణ్యः అది ఏకవచనः. మరకతమణ్యః ప్లూరల్ బహువచనం. మణి అంటే ప్లూరల్ అమ్మ. ఓకే. శోభంతే స్మ. సహ తాన్ ఏవ ఖాదన్ కైశ్చిదేవ దినైః తథా స్థూలః ఇతి. తథా స్థూలః మాంసలః కకుద్మాన్ అర్థాత్ మాంసలః బలభాంశ్చ అభవత్ యత్ సహ భగవతః శంకరస్య కకుద్మాన్ అర్థాత్ మాంసలః. పీనః అర్థాత్
స్థూలः पीनः अर्थात् स्थूलः ककुद्मान् अस्तात् मांसलः बलवान् अर्थात् बलभांश्च अभवत् बलभांश्च अभवत् यत् सः भगवतः शङ्करस्य वाहनभूतः अन्धी इव अशोभत् నంది నంది अशोभत నంది నంది అని ఉండాలి కదా, నంది అంది నాస్తి అని नन्दी नन्दी అంది इव అని పడింది. नन्दी నంది वा अशोभत नन्दी इव अशोभत सः सः प्रतिदिनमपि क्रीडार्थं शिखराणां वल्मीकिशिखराणां शिखराणाम् अग्रभागान् स्वशृङ्गाभ्यां विदारयन् गर्जति स्म विदारयन् साधु गच्छति स्म साधु चेदमुच्यते साधु च इदम् उच्यते సాధు ఇచ్చ ఇదం ఉచితే సాధు అంటే ఎవరు నీతి వాక్యం చెప్పేవాళ్ళు ఇది ఉచితే ఇది చెప్తారు సాధువులు ఇది చెప్తారంటే మా నీతి వాక్యం చెప్పేవాళ్ళు ఇది చెప్తారని చెప్తున్నాడు అంటే ఇక్కడ మనం నీతి చెప్పబోతున్నాడు ఏదో మళ్ళీ అది ఓకే అగ్రం కిం అవగాహన అభవత్ మీకేం అర్థమైంది వదతు సంజీవకస్య ఆయుః న సమాప్తమాసీత్ సంజీవకः జీవితः एव न मृतवान् न मृतवान् इति असत्यमस्ति न मृतवान् इति असत्यमस्ति जीवितः अस्ति खलु असत्यम् उक्तवन्तः ते असत्यम् उक्तवन्तः संजीवः न मृतवान् तत्र एव जीवितः आसीत् तदनन्तरकाले यमुनाजलेन किमर्थं जीवितः आसीत् आयुः न समाप्तम् न समाप्तम् अभवत् आयुः समाप्तम् आवश्यकं भवितुम् आवश्यकं खलु मरण आवश्यकं चेत् मरण आवश्यक कृते किम् आवश्यकम् आयुः समाप्तम् आवश्यकम् आयुः समाप्तं न अभवत् सो मृत्युदेवता न आगच्छति यमदेवता यमदूतः न आगच्छन्ति खलु तत्कारणात् न मृतः तथैव स्थितवान् सः सञ्जीवकः अतः सः न मृतः जीवितः अस्ति जीवितः एव सः जीवितः एव तदनन्तरं किम् अभवत् यमुनाजलेन मिश्रिताः शीतलाः यमुनाजलेन मिश्रिताः शीतलाः अर्थात् किम् यमुनाजलेन नदी अस्ति यमुना नदी अस्ति अतः तीरे कथमस्ति वायवः कथमस्ति आसन् वायवः बहु शीतलम् आसन् वायवः बहु शीतलम् आसन् कथं शीतलम् आसन् वायवः जलमुपरि जलमिश्रेण शीतलम् आसीत् जलमिश्रेण वायवः शीतलम् आसीत् कस्य जलमिश्रेण यमुना नदी यमुना नद्याः जलमिश्रेण शीतलाः वायवः किम् अभवत् यदा तदुपरि अवहत् कस्य उपरि यमुना नदी उपरि वृषभः सञ्जीवनाम वृषभः सञ्जीवकः उपरि अवहत् तदा तैः अर्थात् शरीरं कंपितम् संतर्पितम् आचार्येषु संतर्पितम् अर्थात् संवर्धितम् अभूत् सम्यक् तर्पितं सर संजीवकं तत्रैव प्रत्यज्य आनन्ददानि रचितानि शरीरं प्राप्तवान् संतर्पितं सम्यक् एव संतर्पितं शरीरं संतर्पितं च अभूत् संतर्पितं संवर्धितं
సంతర్పితం సాటిస్ఫైడ్ అంటే మహోదయ డిక్షనరీలో సాటిస్ఫైడ్ అని ఉంది. సాటిస్ఫైడ్ సంతర్పితం తృప్తి అభవత్ తృప్వాన్ అభవత్. ఓకే. స్వాస్థ్యం అభవత్. స్వాస్థ్యం భూత్వా కించిత్ సంవర్ధితం. హాయిగా ఉందంటాం చూసారా, హాయిగా ఉందంటాం. శరీరం సంతృప్తం అభవత్. క్లేశాः సర్వాः గతవాన్. ఆరోగ్యం సంవర్ధితం అభవత్ అంటే ఆరోగ్యం అభవత్. వర్ధమాన్ అపి అభవత్. అభూత్ అర్థాత్ అయ్యను. he became past tense. అభూత్. సహ కథంచిత్ తతః కథంచిత్ తథా ఉత్థాయ యమునా నద్యాః తీరం ప్రాప్తవాన్. యమునా తటే ఆగత్వాన్. ఆగత్య కిం కృతవాన్? తత్ర బాలతృణాని సమ్యక్ ప్రవృద్ధాని ఆసన్. కుత్ర యమునా తటే జలమపి భవిష్యతి, కించిత్ సమ్యక్ వాతావరణమపి భవిష్యతి, తత్ర స్థలమపి భూమి అపి సమ్యక్ వర్ధనం సమ్యక్ శక్తి భవిష్యతి. తత్కారణాత్ అత్యంత ఉత్తమ గ్రాసం భవిష్యతి. గ్రాసం భవిష్యతి. తత్ బాలతృణాని అర్థాత్ లేత గడ్డి. అతి బాలతృణాని సమ్యక్ ప్రవృద్ధాని ఆసన్. ప్రవృద్ధాని అర్థాత్ వర్ధమానః ఆసన్. పెరిగి ఏపుగా పెరిగి ఉన్నాయి, లేత గడ్డి. ప్రవృద్ధాని ఆసన్. కే ఆసన్? తృణాని ఆసన్. అగ్రభాగాః మరకతమనయః అర్థాత్ అత్యంత ఉత్తమ. మరకతమనయః ఇవ. పచ్చరాయిని పోలిన. మరకతమనయ అంటే వెలుగుతున్నాయి. పచ్చరాయిని పోలిన లేత గడ్డి ఏపుగా పెరిగి ఉంది యమునా నది తీరంలో. మహోదయ, ఐ థింక్ నెట్ పోయినట్టుంది సార్. నెట్ లేనట్టుంది, ప్రాబ్లం ఉంది. ఉపపేదే అంటే ఏంటండి తెలుగులో? తెలీదు. ఉపపేదే నా జానామి. ఎక్కడుందండి అది? పైన మూలం కింద పదచ్ఛేదంలో ఉందండి. యమునా తటం ఉపపేదే. పద ధాతువు వెళ్ళడాన్ని సూచిస్తుంది. సో ఉపసర్గపూర్వక పదధాతువు యొక్క లిట్లకారము మరి పేదే అని వస్తే ఏమిటో, అంటే పాస్ట్ టెన్స్ సూచిస్తోంది అనుకుంటున్నా. మళ్ళా మహోదయ్ గారు వచ్చారు, ఆయన కోహోస్ట్ అయ్యారులేండి. నాది బ్యాటరీ అయిపోయింది, మీరు మాట్లాడుతుండండి, నేను ఛార్జర్ తీసుకొస్తాను. జస్ట్ లెట్ us క్లోజ్ ఇట్. అయిపోయింది, సమయం అయిపోతాం అనుకుంటా. లెట్ us క్లోజ్ ఇట్. అത്ര స్థాపయామः పునః పఠామः. किञ्चित् तात्पर्य शारदाजी अत्र समाप्तं करोतु. तात्पर्यं कृत्वा समाप्तं करोतु. इदानीम् आगच्छामि. अस्तु, ధన్యవాదాలు शारदा. सुरेश गारु ధన్యవాదాలు. ప్రార్థన అమ్మమ్మ శారదా మాత కొంచెం అది ఫినిష్ చేయరా, తాత్పర్యం ఫినిష్ చేయరా? జనగణమన ఈ రెండు तात्पर्य एकवारं उक्त्वा जनगणमन प्रार्थनागीतं पठामः. तात्पर्य एकवारं वदतु शारदाजी. शारदा भगिनी भवती अस्ति वा नास्ति वा?
అస్తు కోపి అన్యः కోపి नास्ति वा शारदा भगिनी ఇంకెవరు చెప్పడానికి अहं ఇష్టపడ वदामि ఎవరు చెప్పగలుగుతారు? महोदय వదతు अहं వదతు वदामि భవతి వదతు భవతి వదతు. तात्पर्यं सञ्जीवकस्य आयुः न समाप्तमासीत् अतः सः न मृतः यमुनाजलेन मिश्रिताः शीतलाः वायवः यदा तत्परि తదుపరి अवहन् तदा तैः तस्य शरीरं संवर्धितं च अभूत् सः कथञ्चित् ततः కథంచిత్ అక్కడ సున్నా లేదు మహోదయ. కథ అంటే ఇని ఉంది కథంచిత్ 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 ततः उत्थाय उत्थाय यमुना नद्याः तीरं प्राप्तवान् तत्र बालतृष्णानि सम्यक् प्रवृद्धानि आसन् तेषाम् अग्रभागाः मरकतमणयः इव शोभन्ते स्म. सः तान् एव खादन् कैश्चित् क्षमता महोदय कैश्चिदेव दिनैः तथा स्थूलः मांसलः बलवांश अभवत् यत् सः भगवतः शङ्करस्य वाहनभूतः नन्दी इव अशोभत न क्षम्यतां महोदय. सः प्रतिदिनमपि क्रीडार्थं शिखराणाम् अग्रभागान् शृङ्गाभ्यां विदारयन् गर्जति स्म. సో తత్ర సంజీవకः न మృతः సంజీవకः జీవితः एव. సంజీవకः తదనంతరం కిం అభవత్? యమునా తీర శీతలవాయునా ఆహ్లాదవాతావరణేన వర్ధమానः అభవత్. ततः उपरि आगतवान्. आगत्य तत्र तृणानि अस्ति. तृणानि मकरग्राणि मकरतमणयः इव शोभन्ते. तानि खादितवान्. तानि शिखराग्राणि तृणानि खादितवान्. तदनन्तरं स्थूलः मांसलः बलवान् अभवत्. तदनन्तरं అభవత్ కదా అభవన్ కాదు ఏకవచనం అభవత్ అభవత్. సో తదనంతరం కిం కృతవాన్? కథం భూతः అభవత్? శంకరస్య నంది ఇవ భూతः అభవత్. వాహనభూతः శంకరస్య వాహనభూతः నంది ఇవ అభవత్. అర్థాత్ అతి బలవాన్ అభవత్. అతి బలవాన్ భూత్వా కిం కృతవాన్? క్రీడనం ఆరంభం కృతవాన్. క్రీడా ఆరంభం కృతవాన్. క్రీడా కృతే కిం కరోతి? కిమపి వల్మీకం దృష్ట్వా శిఖరాగ్రాణి తస్య శృంగాభ్యాం విదారయతి. విదారయతి ప్రథమం శృంగాభ్యాం విదారయతి ఫస్ట్.
विदारयन् किं करोति? विदारयन् किं करोति? गर्जति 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 स्म। అది ఇది అక్కడ స్థాపయామः। ఇదాनीं ప్రార్థనా కుర్మः। శారదా ఉన్నారా లేదా? నేను పాడేనా? లేదు, నేను పాడేస్తానులేండి మహోదయ. అస్తు అస్తు अस्तु। अत्र समापनं कुर्मः। अग्रभागम् आगामि कक्षायाम् आगामि रविवासरे पठामः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहिषां गोब्राह्मणस्य शुभमस्तु नित्यं। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽहं शोभरहितो शोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः। अदनाः सदनाः सन्तु जीवन्तु शरदां शतम्। सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् भवेत्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। स्वस्ति। अस्तु, धन्यवादः। इदानीं जनगणमणि सर्वेभ्यः उत्थाय गायामः। उत्थाय गायामः सर्वेभ्यः। अस्तु। जनगणमनाधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उच्छल जलधितरंगा। तव शुभ नामे जागे तव शुभाशिष मागे गाहे तव जय गाथा। जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद। जय श्रीराम। जय श्रीराम। जय भारतम जय संस्कृतम। नमस्कारः। धन्यवादः। नमस्कारः। धन्यवादः। धन्यवादः आचार्य। धन्यवादः। नमस्कारः। आगामि रविवासरे मिलामः।